సంక్రమణం సంక్రమణం సంస్కృత సంక్రమణం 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 సంస్కృత సంక్రమణం. వందే సంస్కృతమాతరం. సర్వేభ్యః సుప్రభాతం. స్వస్తి శ్రీ శార్వరి కార్తీక శుక్ల ద్వితీయాయాః మంగళవాసరస్య తదను వింశత్యుత్తర ద్విసహస్రవర్షస్య నవంబర్ 17 దినాంకస్య వార్తాసు భవతాం సర్వేషాం హార్దం స్వాగతం. ఇయం సంస్కృతభారతి తెలంగాణ. సంప్రతి వార్తాః శ్రూయంతాం. ప్రవాచకః అంబాళం పార్థసారథిః. వార్తా సంపాదకः శ్రీ సామల మోహనः. అద్యతన వార్తాः. అమెరికాయాం అధ్యక్ష నిర్వాచనే అవినీతిः సంజాతా इति ट्रम्प वर्यस्य अनुयायिनः श्वेतभवनस्य समीपे आन्दोलनानि आरब्धवन्तः. तथैव बैडेन् वर्यस्य अनुयायिनः अपि तत्र आगमनकारणात् द्वयोः मध्ये युद्धं प्राचलत्. एतस्मात् श्वेतभवनस्य समीपे आरक्षकवलयं वर्धितवन्तः. ब्रिटन् देशे 30-2000 वर्षाभ्यन्तरे पेट्रोल् डीजल् इन्धन कार् यानानां निषेधार्थं सर्वकारः प्रयतते. एतस्मिन् विषये आगामि सप्ताहे यूके प्रधानी श्री बोरिस् जान्सन् महोदयः निश्चितरूपेण प्राकटिष्यति इति च समाचारः. भारत प्रधानी श्रीमान् नरेन्द्र मोदी वर्यः ह्यः राजस्थान राज्ये पाली प्रान्ते जैनाचार्यः श्री विजयवल्लभ सुरेश्वरजी महाराज महोदयस्य 150-100तम जयन्तुत्सवान् पुरस्कृत्य श्री सुरेश्वर महोदयस्य 150-100 पदात्मकं शान्तिविग्रहमेकम् अर्थात् स्टैच्यू ऑफ पीस अंतर्जालीय माध्यमेन आविष्कृतवान्. एषः विग्रहः पंचलोहैः विनिर्मितः इति विशेषः. बिहार राज्यस्य मुख्यमंत्री रूपेण जेडीयू दलस्य श्रीमान् नितीश कुमार वर्यः राज्यपालस्य श्रीमान् फगु चौहान महोदयस्य आध्वर्यवे ह्यः 7मवारं प्रमाणस्वीकारम् अकरोत्. तथैव सह मुख्यमन्त्रिणौ रूपेण बीजेपी दलस्य तारा किशोर वर्यः रेणुदेवी भगिनी च प्रमाणस्वीकारं कृतवन्तौ. विजयवाटिकायाः इन्द्रकीलाद्रिपर्वते ह्यः कनकदुर्गा मातुः मूलस्वरूपं विविधवर्णयुत विशेषकङ्कणैः अलङ्कृतवन्तः. कार्तिकमासं पुरस्कृत्य दुर्गामल्लेश्वरस्वामी आलयेन सह अन्येषु आलयेषु अपि आकाशदीपान् संस्थापितवन्तः. तथैव श्रीशैले कार्तिकमहोत्सवाः ह्यः प्रारब्धाः. एते उत्सवाः ह्यः आरभ्य आगामि डिसेम्बर् मासस्य 14 दिनाङ्कपर्यन्तं प्रचलिष्यन्ति. एतेषु उत्सवेषु प्रतिदिनं भ्रमराम्ब समेत श्री मल्लिकार्जुनस्वामिने चतुर्वारं आर्जिताभिषेकान् करिष्यन्ति. कोमरिन् प्रान्तेषु अभिभूत उपरितल आवर्तनं दक्षिणकोस्तान्ध्रतीरस्य समीप नैऋति गंगासागरपर्यन्तम् अभिव्याप्तं वर्तते. एतेन कारणेन आगामि दिनद्वयं यावत् आन्ध्रप्रदेशे सामान्यवृष्टिः क्वचित् अतिवृष्टेः च संभावना इति वातावरणशाखा समसूचयत्. ह्यः तेलंगाणायां टीएस बीपास जालपुटम् आईटी मंत्री श्रीमान् केटीआर वर्यः आरब्धवान्. अस्य जालपुटाधारेण भवन निर्माणस्य स्थलक्रय विक्रयणस्य च अनुमतिः सरलतया प्राप्तुं प्रजाः शक्ष्यन्ति. जालपुटमिदं तेलुगु आंग्लम् उर्दू इत्यादि त्रिभाषासु अपि उपयोगार्थम् अवकाशः वर्तते इति. ह्यः भाग्यनगरस्य HCU विश्वविद्यालये अमेटिस् सेंटर भारतस्य उपराष्ट्रपतिः श्रीमान् वेंकय्य नायडु वर्यः प्रारब्धवान्. अनन्तरं भाषमानः नायडु वर्यः भारतस्य स्वातन्त्र्यप्राप्तेः अनन्तरम् इदानीं पर्यन्तं 100% साक्षरतां प्राप्तुम् अशक्ताः. नूतन विद्याविधानकारणात् सम्पूर्णताम् आप्तुम् अवकाशः भवितुम् अर्हति इति च अवोचत् इति वार्ताः. अद्यतनं सुभाषितम्. मतयो यत्र गच्छन्ति तत्र गच्छन्ति वानराः शास्त्राणि यत्र गच्छन्ति
ತತ್ರ ಗಚ್ಚಂತಿ ವೈ ನರಾಹ. ಭಾವಃ ಮನಸಃ ಆಲೋಚನಾನಿ ಯತ್ರ ಗಚ್ಚಂತಿ ತತ್ರ ಯೇ ಗಚ್ಚಂತಿ ತೇ ವಾನರಾಹ. ಶಾಸ್ತ್ರಾನುಸಾರಂ ವಿವೇಕಾನುಸಾರಂಚ ಯೇ ಗಚ್ಚಂತಿ ತೇ ಏವ ನರಾಹ ಅರ್ಥಾತ್ ಮನುಷ್ಯಾಃ. ವಾನರ ನರಯೋಃ ಏಷಃ ಏವ ಭೇದಃ. ಅಸ್ತು, ಶ್ವಃ ಪ್ರಭಾತೆ ನೂತನವಾರ್ತಾಭಿः ಸಹ ಪುನರ್ಮೇಲಿಷ್ಯಾಮः. ತಾವತ್ಪರ್ಯಂతం ಮಂಗಳಂ ಭವತು. ಧನ್ಯವಾದಾः. ಯತ್ರ ಯತ್ರ ಗಚ್ಚತು ಪಶ್ಯ ತತ್ರ ಸಂಸ್ಕೃತಂ.